ओम ऋग्वेदोक्तं देवी सूक्तम् अहमित्यष्टचर्षर सूक्तस्य वागाम्मणिरुचिः सच्चित्सुखात्मकाः सर्वगत परमात्मा देवता द्वितीयाय रोजो भग जग जगति शिष्टानां दृष्टुपछन्द देवी महात्म्यपाठे विनियोगः ओम ध्यानम् ओम सिंहस्ता शशिशेखरा मरकत प्रख्यैष्वतुभिभुजैः शङ्खं चक्रधाराधनुं शरांश्च ददति नेत्रैस्त्रिभिः शोभिता अमुत्काङ्गं दारकङ्कण रणत्काञ्चीरणनुपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला ॐ देवी सूक्तम् अहं रुद्रेभिः वसुभिश्चराम्यहमादितैरुत विश्वदेवैः अहं मित्रा वरुणो वरुणो भा बिभर्म्यहमैन्द्राग्न्यहमैश्विनो भा अहं सोममहानस्यं बिभम्यहं त्वष्टारमूत पूषणं भगम् अहं ददामि द्रविणमं अविस्मते सुप्तिभ्ये यजमानया शून्यते अहं राष्ट्रसंगमनी वसुनां दिग्दर्शी प्रथमां यज्ञानां तामादेवा व्यददु पुरुत्रा भूरिस्तात्रां भूया वेशयन्तीं मया सोन्नमति यो विपश्यति य प्रणाति यं शृणोत्युक्ताम् अमुं तवो मां तव क्षन्ति श्रुतस्वदिवं ते ददामि अहमेव स्वयमिदं वदामि जुष्टं ते देवेभिरूपमनुशोषेभि यं कामयेतं तमुग्रं कृणोमि तं ब्रह्मणां तमूषिं च सुरेषु मेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मदीषे सर्वो हन्तवाहु अहं जनाय समुदं कृणोम्यहं द्याव्या पृथिव्या बिभेष अहं शुभे पितरमस्य मुद्यानं योनिरप्स्वन्तः समुद्रे ततो भीतिष्ठे भवान् विश्वो तामुं द्यां भस्मणाप स्पोषामि अहमेव वातैव प्रभाम्यारभामाणा भुवनानि विश्वा परो दिवा परेण पृथिव्येतावती महीना सम्बभूव ॐ देवी सूक्तम् सत्यसन्धमो कामान् पुनर्भवन्तु मनोरथां मा दिव्यार्णस्तु ॐ देवी सूक्तं नमो दिव्यमादिविश्वाय सदन्नो नमो भगवते पद्याय नेता प्रणदास्मदा रुद्राय नमो नित्याय गुज्ये दर्जे नमो नमः ज्योत्स्नाय रूपिण्ये सुगाय सदं नमो कल्याण्ये प्रणितां बुद्धे सिद्धे कुर्मो नमो नमः नैऋत्ये भूतां लक्ष्मे सावन्ये ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये ख्यात्ये तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरुद्रायै नतास्तास्ते नमो नमः नमो जगत्प्रतिष्ठायै तैभ्ये कृत्ये नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिदा नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु चैतन्यते विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु ख्यान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु यातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु ब्रह्मरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्ति देवी नमो नमः। चिदिरूपेण या कृष्णम् एतद्व्याप्त्य स्थितः जगत् नमस्तस्यै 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 नमो नमः। सुतासुरौ पूर्वमभीष्टसंशयाः तत्तासुरेन्द्रेण दिनेषु सेविता करोतु सा न शुभहेतुरीश्वरी शुभानि भद्राण्ययं रुचापद। या संवदं चोद्धत दैत्यतापिदै रश्माभिराभिरीषा च सुरेन्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्ति। ॐ तन्द्रोक्तदेवी सूक्तं सत्यसुन्दरकामा